नमः सुधानवासिने नमः मांसास्ने नमः सर्पराजसे नमः स्वरांकृते नमः रक्तपाय नमः पानवाय नमः सिद्धाय नमः सिद्धिदाय नमः सिद्धिसेवितानां कंकालाय नमः कालसकनाय नमः कालाय नमः काष्ठाय नमः धनवे नमः धनवे नमः त्रिनेत्रे नमः बहुनेत्रे नमः पिंगललोचनाय नमः सुरवाणे नमः पुत्रवाणिने नमः कंकालिने नमः धूम्रलोचनाय नमः अभिनवे नमः नादाय नमः भूताशाय नमः योगिनीपतये नमः धनदाय नमः धनहरिणे नमः धनावते नमः प्रीतिभावनाय नमः नागहाराय नमः नागपाशाय नमः नागपाशाय नमः गोमकेशाय नमः कालापते नमः कपलाय नमः कमनीयाय नमः कालदेय नमः त्रिलोचनाय नमः ज्वालनेत्राय नमः धिसिकिने नमः विलोचनाय नमः त्रिनेत्रगणाय नमः जिन्दाय नमः शान्ताय नमः शान्तजनप्रियाय नमः वटुकाय नमः वटुवेशाय नमः खड्गाङ्गवरदाय नमः बुधाक्षाय नमः पशुपतये नमः दीक्षिताय नमः परिचरकाय नमः भूताय नमः दिगंबराय नमः सूराय नमः हरणाय नमः पांडलोचनाय नमः प्रशांताय नमः मुनिने नमः नागभगवते नमः जुम्मणो मोक्षस्कंधाय नमः भीमरक्षणोद्भवाय नमः सुतनिरामिनमुख्याय नमः दैक्षाग्ने नमः मुंडभूषिताय नमः बलिविजय नमः बलान्विकाय नमः बलाय नमः बलविक्रमाय नमः सर्वापत्तरणाय नमः दुर्गाय नमः दुष्टभूतसेविताय नमः कामिने नमः कारणदे नमः कांताय नमः कामिनी वसुते नमः वसने नमः सर्वसिद्धिप्रदाय नमः वैश्याय नमः भवे नमः विष्णुवे नमः श्रीकालभैरव अष्टोत्तरशतनां पूजां समर्पयामि जंटल సంస్కారం మనసులో కొన్ని చెప్పుకొని వచ్చేసి చెక్కలు చేసేయండి పక్కన వేసేయండి దీపారాధన పడకుండా వేసేసేయండి ఓకే మీరు కూడా రండి రాజ్యం తరపునారండి చూసినా అక్కడ కవర్లో కూడా ఉన్నాయి కవర్లో అమ్మా ఇంకెవరు ఉన్నారా?